నారాయణీయం మొదటి దశకం మొదటి ఐదు శ్లోకములు సాంద్రవబోధాత్మకమనుపమితం నిర్ముక్తం నిత్యముక్తం నిగమశత సహస్రేణ నిర్భాస్యమానం అస్పష్టం दृष्टमात्रे पुनरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तथावद्भाति साक्षात् गुरुपवनपुरे भाग्यं जनानाम् एवं दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलब्धे यधन्यवा वाचा धिया वा भजति बतजनः क्षुद्रतैव स्फुटेयं एते तावद्द्वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनम् गुरुपवनपुराधीशा मेवाश्रयाम सत्वं यत्तत् पराभ्यम परिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुश श्रूयते व्यासवाक्यं तत् स्वच्छात् च्छादितपरसुखचिद्गर्भनिर्भाणसरूप तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहेते निष्कम्पे नित्यपूर्णे निरवधि पीयूषरूपे निर्लीनाणेकमुक्तावलि सुभगतमे निर्मलब्रह्मसिन्धौ कल्लोलोल्लानतुल्यं खलु विमलतरं सत्त्वमहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस् त्वत्कलास्वेव भूमन् अपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीनाप्रकृतिरसतिकल्पा अपि कल्पदिका कल्पादिकाले तस्या संशुद्धमंशं कमपि तम तिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा ददासि स्वमहिमविभवाकुण्ठवैकुण्ठरूपम्